सदसद, सद्वाद, असद्वाद, सदसद्वाद के लिए अभी चर्चा हो रहे हैं। सदसद वादस्य अर्थः कः इत्युक्ते अस्य जगतः उत्पत्तेः कारणं सत्त्वा असत्त्वा सदसत्त्वा इत्यादि विचारः अत्र क्रियते। अस्मिन् ग्रन्थे पंडित मधुसूदन ओझा महोदयेन बहूनां वादानां विचारः आविष्कृतः। तत्र नित्यविज्ञानवादः, अनित्यविज्ञानवादः, नाम क्षणिकविज्ञानवादः, आनन्दविज्ञानवादः, तथैव कर्माद्वैतसिद्धान्तः, ब्रह्माद्वैतसिद्धान्तः, तदैव द्वैताद्वैतसिद्धान्तः। कर्माद्वैतसिद्धान्तः नाम असद्वादः, ब्रह्माद्वैतसिद्धान्तः नाम सद्वादः, एवं द्वैताद्वैतसिद्धान्तः नाम सदसद्वादः। एवं रूपेण विचारः आविष्कृतः। एतदतिरिच्य रसबलैक्यसिद्धान्तवादः, एवं असत्कार्यवादः, सत्कार्यवादः, मिथ्यावादः नाम मिथ्याकार्यवादः, सदसत् पदार्थ निरूपणम्, एवं प्रागाभाव समुचित कारणवादः, तथैव अव्यक्ताक्षर विकल्पः इत्यादि अनेके अंशाः समाविष्कृताः ओझा महोदयेन। मधुसूदन ओझा महाशयेन ग्रन्थेऽस्मिन् प्रत्यय प्रकृति ऐकात्म्य अभिकार्य स्वगुण सामंजस्य अक्षर इति सप्तविधाः विमर्शाः अपि समाविष्कृताः। एतेषु विमर्शेषु समग्रतया यदि वयं पश्यामः तर्हि सत् असत् सदसत् वादानां तत्र विचार एव क्रियते। अत्र पंडित मधुसूदन ओझा महोदयेन असत् सत् सदसत् वादानाम् आरंभे कश्चन विषयः उक्तः। एतावत्पर्यन्तम् अस्माकं प्रभाकर प्रसाद महाभागाः रसबलैक्य विषये उक्तवन्तः। तद्वत् रसं विना बलं नास्ति, बलं विना विशुद्धवेषः रसः नास्ति। तस्मात् तस्मिन् सदसद् विवादः न कार्यः। रसविषये बलविषये विवादः नास्ति, सद्विषये असद्विषये सदसद्विषये विवादः नास्ति, किन्तु विवादः अन्यत्र वर्तते। सर्वे अंगीकुर्वन्ति ब्रह्माणम् अंगीकुर्वन्ति। परः यः आत्मा वर्तते सः पुरुषः विशिष्टरूपः अव्ययः उत्तमस्य। तस्य नित्यस्य आत्मगुणाः त्रयः स्युः, प्राणः मनः वाक् इति। तस्य रूपाणि एतानि नित्यानि भवन्ति, एतानि न विकल्पन्ते। येषां त्रयाणां नामानि असत् सत् सदसत् इति अत्र उच्यते। एतेषां विषये एव वादः कार्यः। नाम इदमग्रे अस्य जगतः अग्रे सदासीत् वा असदासीत् वा सदसदासीत् वा इति विचारः क्रियते। अस्मिन् विचारे ओझा महोदयेन आदौ असन्मूलक वृष्टिविचारः कृतः। असन्मूलक वृष्टिविचारे प्रथमं तैत्तिरीय ब्राह्मणे असतः मनः असृज्यत, प्राणात् मनः अभूदिति
प्राणः अग्रे आसीत् इति प्रजापतिर्वा इदमग्र आसीत् इति सृष्टिं ऋषयः आहुः इति उक्तवन्तः। अयं प्रजापतिः मनः सृष्ट्वा असौ मन एव अभूत्, वाचं सृष्ट्वा सः वाग् बभूव। येषां मते इहोक्तरूपः प्राणः एव प्रजापतिः। अस्मिन् मते प्राणः मृत्युर्भवति, मनः अमृतं भवति। मृत्युरूप प्राणात् सृष्टिरभूत् इति उच्यते। मृत्युः गतिस्वभावः, अमृतं स्थितिस्वभावं भवति। प्राणः स्वभावेनैव चलो वर्तते। तस्मात् मृत्युः असत्प्राणः नाम मृत्युरूपः असत्प्राणः इति ब्रुवन्ति ऋषयः। अत्र प्रारम्भे एव यद्ब्राह्मणे शंसति तैत्तिरीये मनो असतः असृज्यत तत्र भाव्यं प्राणान् मनो अबूदिति चर्षयस्ते प्राणा इहासीत् तदिहाग्र आसीत् इति ओझा महोदयेन प्रारंभ श्लोके एव लिखितमस्ति। अत्र अग्निचित्या विषये, वेदे उक्त अग्निचित्या विषये महर्षिणा याज्ञवल्क्येन उक्तरीत्या अखिलः सृष्टिः असतः एव अभूत् इति तपोभिः ऋषिभिः विश्वं सर्वं श्रमतः सम्यक् दृष्ट्वा असतः प्राणाः जाताः इति उक्तवन्तः। किञ्चित् पूर्वं गोपाल प्रसाद महोदयेन उक्तं ऋषयः प्राणाः नाम ऋषयः इति। ऋषयः प्राणाः इति उच्यन्ते। प्राणस्वरूपाः ऋषयः तत्र वर्तन्ते इति अत्र आविष्क्रियते। एवं असतः प्राणाः जाताः इति, असदेवाग्रे आसीदिति, प्राणमध्ये इह इन्द्रः तिष्ठति स एव प्रेरितः अन्ववीक्षणं प्राणात् प्राणान् प्रकाशयति। प्राणमध्ये यः इन्द्ररूपः वर्तते स एव एतान् प्राणान् प्रकाशयति। प्रकाशिताः प्राणाः पृथक् पृथक् सप्त अतः अधिकाः ततः अधिकाः पुरुषाः अभवन्। एवं अत्रोत्पन्नाः प्राणाः सर्वे अन्योन्य संसर्गवशात् सर्वविधं श्रियं सृजन्ति। उत्पन्नैः सप्तभिः तैः पुरुषैः क्रमशः नीतक्रमेण एकः पुरुषः अभूत्। तमेव प्रजापतिरिति प्रविदन्ति ऋषयः। ये प्राणाः इति ऋषयः वदन्ति ते प्रथमतः आसन्। ते अत्र पुरुषस्य उत्पत्तिः कथं भवति इति उक्तवन्तः। अयमेव प्राणमयः प्रजापतिः पश्चात् तपस्तप्त्वा सृष्टिं क्रमशः चकार इति तैत्तिरीय ब्राह्मणे उक्तविषयः यः वर्तते सः मधुसूदन ओझा महाभागेन अत्र समाविष्कृतः। सर्गे असतो अबूदखिलो यथायं तदाग्निचित्या विषये महर्षिः स याज्ञवल्क्यो भगवान् अवोचत् तदुक्तरीत्या निरूप्यते सः। ओझा महाशयेन याज्ञवल्क्य महर्षिणा यदुक्तं तदेव अत्र निरूप्यते इति उक्त्वा असत्कार्यस्य नाम असदेव इदमग्र आसीत् इति वाक्यस्य निरूपणं कृत्वा अत्र असद्वादस्य असदेव आसीत् इति वादः यद्वर्तते तत्र एतद् आविष्कृतवन्तः। एवं असतः प्राणाः मनः एवं पुरुषाः ततः कश्चन पुरुषः स एव प्रजापतिः स प्रजापति एव तपस्तप्त्वा सृष्टिं सर्वं कृतवान् इति अत्र निरूपितं वर्तते।
अस्मिन् वादे असदेव मूलं भवति। एवं रूपेण ओझामहाशयेन सन्मूलकवृष्टिविचारोऽपि कृतः। ततः पश्चात् सदसन्मूलकवृष्टिविचारः कृतः। अत्र सन्मूलकवृष्टिविचारे आदौ उक्तमस्ति सत्तु प्रतिष्ठात्मकतत्त्वमाहुः सत्तामुपादाय तु जायतेऽर्धः तस्मात् सदेव प्रथमं तदासीत् ततो अभवत् प्राण इदं मनोवा इति उक्तवन्तः। सत्तु प्रतिष्ठात्मकतत्त्वमाहुः इति सत् विषये उक्तवन्तः। सदेव अस्य जगतः मूलाधारः। सत्तामुपादाय अवस्थान्तरेण अयं प्रपञ्चः जायते। सदेव प्रथमम् आसीत्। सतः एव प्राणः मनः वाक् इत्यादीनि सञ्जातानि इति निरूपितवन्तः। एवं ततस्तु तेजः तत आप एताः अद्यो अन्नमेते इह देवता स्युः सद्देवता तासु पुनः प्रविष्टा जीवात्मना ताः त्रिवृतोऽपि चक्रे रूपैस्थिता रोहित शुक्लकृष्णैः तिस्रोऽपि तेजसि यत्र कुत्र वा नाग्नौ न सूर्ये न विदौ न विद्युति स्यात्तत्त्वमन्यत् किल रूपतत्रयात् इति श्लोकत्रयात् ओझा महोदयेन उक्तरीत्या सतः तेजः तेजसः आपः अद्भ्यः अन्नम् एताः क्रमशः सम्भूताः। एताः देवताः बभूवुः। एतासु पुनः ये सम्भूताः देवतारूपेण क्रमशः एतासु पुनः सत् प्रतिष्ठिता भवति। तत्र सद्देवता प्रविष्टा भवति। रक्तश्वेतकृष्णवर्णरूपैः तेज आप अन्नादयः तिस्रोऽपि तेजसि एव यत्र कुत्रापि वा अन्तर्भवन्ति। अग्नौ सूर्ये चन्द्रे विद्युति च न भवन्ति। रूपतः एतत् त्रयात् अन्यत् तत्त्वं स्यात् तदेव सत् इति ते आविष्कृतवन्तः। एवं स्थूलप्रपञ्चं सूक्ष्मजगतः स्थूलजगत् जायते। स्थूलप्रपञ्चेऽस्मिन् वयं पश्यामः सर्वे प्राणिनः अत्र वर्तन्ते। वयं लोके जीवात्मनः स्वरूपं पश्यामः। प्राणिनः कथं वर्तन्ते पश्यामः। अत्र स्थूलरूपेण वदन्ति ओझा महाभागाः व्याघ्रोऽपि सिंहोऽपि वृको वराहः कीटः पतङ्गो मशकोऽपि दंशः यद्यद्भवत्यत्र तदेकमूलं तत्सत् ततः सर्वमिदं बभूव इति। यदा समुद्रात् प्रभवन्ति नद्यः पृथक् वहन्त्यो भुवि दिक्षु दिक्षु समुद्रमेवान्वपि यान्ति तद्वत् सतः प्रजाताः सति सम्भवन्ति इति। ओझा महोदयेन अस्मिन् ग्रन्थे उक्तरीत्या सद्वादस्य निरूपणे व्याघ्रः सिंहः वृकः वराहः कीटः पतङ्गः मशकः इत्यादीनां प्राणिनां जायमानानां सर्वेषां मूलं तत् सत्येव भवति। समुद्रात् समागतं जलमेव नद्यः रूपेण पृथक् पृथक् भुवि विदिक्षु दिक्षु प्रवहति। अवसाने नद्यः समुद्रमेव प्राप्नुवन्ति। तद्वत् सतः सञ्जाताः अपि सति एव प्रविशन्ति इति उक्तवन्तः। एवमेव अन्यदेकम् उदाहरणम् उक्तवन्तः। यदि वेदान्तपरिभाषे यानि वाक्यानि भवन्ति तानि यदि वदामः सर्वे न अवगच्छेयुः। उदाहरणरूपेण यदि वदामः तर्हि सर्वे अवगच्छन्ति।
अत्र सरलरूपेण तत्र सूक्ष्मम् आविष्कृतवन्तः ओझा महाभागाः। न्यग्रोधवृक्षस्य फले प्रभिन्ने धाना स्युः रस्याश्च विभेदनेयम् तत्राणमानं न निभालयन्ते न्यग्रोध एषोऽस्ति महान् स वृक्षः इति। अस्मात् श्लोकात् वयम् अवगच्छामः छान्दोग्योपनिषदि यदुक्तं तदेव अत्र आविष्कृतमिति। अत्यंत लघु बीजात् अपि अतीव विशालः वटवृक्षः जायते। वटवृक्षः बृहद् वर्तते, तस्य बीजः सूक्ष्मरूपेण एव तिष्ठति। अत्यंत स्थूलपदार्थः अपि अत्यंत सूक्ष्मरूपेण स्वकारणे भवति उत्पत्तेः प्राक् इति अत्र भावः। संपूर्णस्य विश्वस्य इदमेव तात्विकं स्वरूपम्। अतीव सूक्ष्मात् आत्मनः सर्वम् इदं जगत् आविर्भूत इति उपनिषदां सिद्धान्तः। छान्दोग्योपनिषदि उक्तं तं होवाच यं वै सौम्य एवं अणिमानं न निभालयसे एतस्य वै सौम्य एषः अणिम्नः एव महान् यग्रोधः तिष्ठति श्रद्धस्व सौम्येन इति स य एष अणिमा ऐताज्ञमिदं सर्वं तत्सत्यं स आत्मा तत्त्वमसि श्वेतकेतो इति वयं द्रष्टुं शक्नुमः। यदा जले निक्षिप्तं लवणं जले सर्वत्र व्याप्तं भवति, पृथक् स्वरूपेण न दृश्यते। यदि जले वयं लवणं स्थापयामः किञ्चित् अनन्तरं लवणं न दृश्यते, लवणं जले अन्तर्लीनं भवति, तस्य स्वरूपं पृथक् न दृश्यते। किन्तु तज्जलस्य बिन्दौ च तल्लवणं प्रतीयते अस्ति एव। जलस्य प्रतिबिन्दौ लवणं वर्तते एव, रुचिद्वारा ज्ञायते। तदा अणिमा सर्वगता अस्ति, तदेव सत्। अणिमा नाम सूक्ष्मरूपत्वं, तत् सर्वगता अस्ति, तदेव सत्। अतः एषः अणिमात्म सत्यं भवति। एतदतिरिक्तं किमपि न भवति, एतदतिरिक्तं किमपि नास्ति एव। अतः एतदेव सद्भवति। तस्मात् सृष्टेः पूर्वं न किञ्चित् आसीत्। सृष्टेः पूर्वम् अद्यापि पश्चात् सदैव भवति इति उद्दालकः आरणिः च सद्वादमिमं स्वसूनवे अवोचत्। अयमेव विषयः सोदाहरणेन पंडित मधुसूदन ओझा महाशयाः श्लोकरूपेण लिखितवन्तः। प्रास्तं यथा सैन्धव किल्यमप्सु व्याप्तं न दृश्येत पृथक् स्वरूपं बिन्दौ च बिन्दौ लवणं प्रतीमः तदाणिमा सर्वगतोऽस्ति तत्सत् येषो अणिमात्मा विदुरैतदात्म्यं सर्वं तु तत्सत्यम् अतो अतिरिक्तं न किञ्चिदत्रास्ति सदेव सृष्टेः पूर्वं सदेवाद्य सदेव पश्चात् यः कौरुपाञ्चालक निवृत्तिः स्थितां ब्रह्म अद्यतिष्ठत् समितिं यशस्विनीं स एष उद्दालक आरुणिः पुरा जगाद सदसद्मिमं स्वसूनवे इति उक्तवन्तः। अनेन अवगम्यते यद् असदिदुच्यते जगतः अग्रे असदिदुच्यते तत् सदैव सतः सूक्ष्मरूपमेव भवति इति। सतः सूक्ष्मरूपमेव भवति इति निरूपणे अस्माभिः
ओझा महोदयेन तत्र बहवः वादाः निरूपिताः। तत्र सत्कार्यवादः इति वर्तते। अनेन सत्कार्यवादेनैव असदेव इदमग्र आसीत् इति वाक्यम् अनुसृत्य सदैव आसीत् इति निरूपणं कर्तुं शक्यते। किमर्थम् इत्युक्ते असदेव इदमग्र आसीत् इत्युक्ते वास्तव कार्यकारणभावादि ज्ञापने प्रवृत्तः असदेव इदमग्र आसीत् इत्यादि श्रुतिवाक्य समूहः। असत्कार्य निषेधार्थमेव एतदुक्तं भवति। असत्कार्यस्य निषेधं कृत्वा निराकृत्य सद्वादस्य निरूपणं क्रियते। अतः असदेव इदमग्रमासीत् इति तत्र उक्तं। यतोहि प्राग् असतः उत्पत्तिः अहेतुकः भवति। कथम् असतः सत् जायते? असतः सत् कथं जायते? अयं प्रश्नः अत्र उदेति। असतः उत्पन्नम् असदात्मकमेव भवति। अत्र पूर्वं गोपाल प्रसाद शर्मा महाभागेन अपि एतदुक्तमस्ति। असदः उत्पन्नम् असदेव असदात्मकमेव भवति खलु। यदा मृदा उत्पन्नं घटादिकं मृदात्मकमेव भवति। मृतः घटः निर्मीयते, घटः मृत् नास्ति वा? घटोपि मृदात्मकमेव भवति खलु। अतः सतः उत्पत्तिः एव सत्यं भवति। सतः उत्पत्तिर्नाम व्यवहारविशेषः हेतुभूतः। तत् अवस्थाविशेषयोगः इत्युच्यते। एकमेव कारणभूतद्रव्यम् अवस्थान्तरयोगेन कार्यमित्युच्यते। एकमेव कारणभूतद्रव्यम् अवस्थान्तरयोगेन कार्यम् इति उच्यते। एकविज्ञानेन सर्वविज्ञानं प्रतिपादयिषितम्। एतत् सत्कार्यवादेन सिद्ध्यति, असत्कार्येण न सिद्ध्यति। दार्शनिकवादेषु अन्यतमः भवति सत्कार्यवादः। अत्र अवस्थाभेदमात्रं स्वीक्रियते। सतः द्रव्यस्य अवस्थान्तरयोगः सत्कार्यः। अत्र उपादान अतिरिक्तं कार्यद्रव्यं नास्त्येव। विशिष्टाद्वैतमते सत्कार्यवादः समर्थितः। यतोहि चान्दोग्य उपनिषदि वयं पश्यामः, पूर्वं गोपाल जी ने सुनाए थे, सदैव सौम्य इदमग्र आसीत् एकमेव अद्वितीयं ब्रह्म इति। अनेन वाक्येन ज्ञायते कार्यकारणभावावस्थाद्वय अवस्थितस्य एकस्य वस्तुनः एकावस्थावस्थितस्य ज्ञानेन अवस्थान्तर अवस्थितस्यापि वस्त्वैक्येन ज्ञाततां मृत् पिंड दृष्टान्तेन दर्शयित्वा श्वेतकेतोः अप्रज्ञातं सर्वस्य ब्रह्मकारणत्वं च वक्तुम् इदमेव अग्रमासीत्, इदमग्रे सदैव आसीत् इति शब्दवाच्यस्य प्रपञ्चस्य सदापत्तिरूपं क्रियां सद्द्रव्यतां च वदति। एतस्मिन् प्रतिपादिते अस्य जगतः जगदुपादानता प्रतिपादिता भवति। यदा जगदुपादानता भवति तदानीं सत्कार्यवादस्य निरूपणं भवति। एकविज्ञानेन सर्वविज्ञान प्रतिष्ठा दृष्टान्तमुखेन चान्दोग्योपनिषदि उक्तरीत्या सत्कार्यवाद एव अत्र प्रतिपादितः। एकमेव कारणभूत द्रव्यम् अवस्थान्तरयोगेन कार्यम् इत्युच्यते। इति सत्कार्येण एकविज्ञानेन सर्वविज्ञानं प्रतिपादयिषितम्। समस्त विश्वस्य
मूलपदार्थः एकः एव। सर्वदा कार्यस्य कारणे सत्तावत् कारणसम्बन्धः परिणाम एवेति। अयमेव परिणामवादः इत्युच्यते। अयमपि विषयः गोपाल महोदयेन अस्याः संगोष्ठ्याः आरम्भे उक्तम्। अतः विश्वस्य कारणे सूक्ष्मरूपेण निक्षिप्तं विश्वं स्थूलरूपेण परिणमति इति स्पष्टं भवति। सांख्य वेदान्तिनां मते भवति कारणकार्यविषये ते वदन्ति कारणादभिन्नं कार्यमिति। किन्तु उपादानकारणे कार्यम् उत्पत्तेः पूर्वमेव कारणरूपेण विद्यते इति। अयमेव सत्कार्यवादः इत्युच्यते। सद्वस्तुनि कार्यं यद्वस्तुनि कार्यं सूक्ष्मरूपेण अंतर्गतं भवति तद्वस्तु कारणं भवति। अयं विषयः इत्थं विचार्यते। अत्र पञ्चविषयाः चर्चनीयाः भवन्ति। ते के इत्युक्ते प्रथमः विषयः भवति अविद्यमानं वस्तु यस्यां क्रियायाम् अपि कर्म न स्यात्। यथा शशविषाणम् उत्पत्तिक्रियायाः नास्पादम्। शशविषाणमेव नास्ति, उत्पत्तिक्रियायां तत् कथं भवति? अविद्यमानं वस्तु सद्वस्तु न स्यात्। एवं द्वितीयः विषयः उत्पन्नं वस्तु यद् वस्तुनः उत्पन्नं तद्वस्तुनः अभिन्नं। मृत्तः घटः उच्यते, निर्मीयते, मृत्तः घटः जायते, घटः भिन्नः मृद्भिन्नः भवति। यद् वस्तुनः एकम् उत्पद्यते तत् उत्पत्तेः पूर्वं स्वस्य कारणस्य स्वरूपेणैव आसीत्। अयं तृतीयः अंशः। चतुर्थः अंशः भवति कार्ये कारणस्वभावः दृश्यते। यथा उदाहरणार्थं पटे तन्तुवत्, आभरणे सुवर्णवत्, घटे मृद्वत्। तथापि पटः तन्तुभ्यः अभिन्नः, आभरणं सुवर्णादि भिन्नं भवति, सुवर्णात् भिन्नमेव भवति। घटः मृदः भिन्नमेव भवति, घटः मृदः अभिन्नः। एवं आभरणं सुवर्णात् अभिन्नं भवति, घटः मृत्तः अभिन्नं भवति, तन्तुः पटः तन्तुभ्यः भिन्नः भवति। एवं कार्यमेव कारणे पूर्वं सूक्ष्मरूपेण आसीत् इति अत्र वादः। कारणसामर्थ्यं कार्ये स्पष्टं भवति। सर्वदा कारणसामर्थ्यं कार्ये स्पष्टं भवति। कारणं कार्यं च एकस्य वस्तुनः भिन्नावस्थे। कार्यं कारणं द्वयमपि एकस्य वस्तुनः भिन्न अवस्थे। अयं भेदः वस्तु उपयोगकाले स्पष्टं भवति, पूर्वं न स्पष्टं भवति। यदा तस्य वस्तुनः उपयोगः भवति तदानीं स्पष्टं भवति। मृद्घटः मृत्तः निर्मितः घटः किमर्थम् उपयुज्यते? जलम् आनेतुम् उपयुज्यते। मृत् नोपयुज्यते। जलम् आवश्यकं चेत् घटः अपेक्षितः, मृत् नापेक्षितः, मृत् नापेक्षितं भवति। अतः एवं कार्यकारणयोः विद्यमानाः भेदाः
क्रियाकलापेषु स्पष्टाः स्युः। तस्मात् सत्कार्यवादे कार्यं कारणं च एकस्मिन् वस्तुनि एव भिन्न अवस्थाः इति निरूपिताः। अस्मिन् मते यदि वयं परिशीलयामः चेत् प्रागाभाव प्रध्वंसाभावो न स्तः। उत्पत्तिर्नाम आविर्भावः, आविर्भावस्य पूर्वावस्था एव प्रागभावः। आविर्भावः न जातः तर्हि प्रागभावः पूर्वावस्था एव भवति। आविर्भूतकार्यस्य कारणात् आविर्भूतकार्यस्य तिरोभाव एव प्रध्वंसाभावः। एवम् अस्माभिः चिन्तनीयं भवति। कारणव्यापारात् पूर्वं कार्यं, कारणव्यापारात् पूर्वं कार्यं सत् एव भवति। लोके बीजनाशानन्तरम् अंकुरमुत्पद्यते। अयं वादः बुद्धमतस्य बौद्धमतस्य वादः भवति। अयमेव वादः अधुना प्रभाकर प्रसाद महाभागेन उक्तमस्ति। ते असद्वादं स्वीकुर्वन्ति, असदेव आसीत् इति। बीजस्य नाशात् परमेव अंकुरः उत्पद्यते, अत्र बीजाभावात् एव अंकुरः जायते इति ते वदन्ति। अतः अभावात् भावः उत्पद्यते इति अभिप्रायः यः वर्तते सः समीचीनः नास्ति। अंकुरस्य कारणं बीज अवयव एव, बीजाभावः नास्ति। न तु तत्र बीजाभावः यदि भवति चेत् तत्र अंकुरमेव आवश्यकं, बीजः अनावश्यकः भवति। बीजाभाव एव कारणमिति चेत् बीजाभावात् सर्वत्र अंकुरमेव आवश्यकं भवति, किन्तु लोके तथा नास्ति। अयं विषयः न्यायवार्तिके तात्पर्यटीकायां स्पष्टं निरूपितः। बाधकाभाव समये दृश्यमानः सत्यप्रपञ्चः मिथ्या इति वचनं न युक्तम्। एवं उत्पत्तेः पूर्वं असत्कार्यम् उत्पत्त्यनन्तरं सद्भवितुम् अवकाशः नास्ति। असत्तु सत् कथं भवति? महानिपुणः अपि, बहु सर्वसमर्थः इति उच्यते कश्चन, सः महानिपुणः अपि कृष्णवर्णं श्वेतवर्णं कर्तुं समर्थः वा? कृष्णवर्णं श्वेतवर्णं कर्तुं केनापि शक्यते वा? तदा असत् सद् न भवति कदापि। अतः कार्यं सत्येव भवति। कारणव्यापाराद् अनन्तरकाले कारणं पूर्वमासीत् कार्यम् अनन्तरमासीत् इति वर्तते खलु। कारणव्यापाराद् अनन्तरकाले एव कारणव्यापारात् पूर्वकालेपि कार्यं सत् एव भवति। विद्यमानवस्तुनः अभिव्यक्तिः लोकसिद्धा। तस्मात् कारणव्यापाराद् अनन्तरं सत्कार्यम् अभिव्यक्तं भवति। कारणव्यापारादेव भवति सत्कार्यम्। अतः पूर्वमपि आसीत् किन्तु तदानीम् अभिव्यक्तं भवति। उदाहरणं किम् इत्युक्ते, मर्दनात् तिलेभ्यः तैलं लभ्यते। तिलाः सन्ति, तिलेषु तैलम् अस्ति एव, मर्दनादेव तिलात् तैलं लभ्यते। कारणरूप तिले कार्यरूप तैलं पूर्वमेव आसीत्। तद्वत् असत् इत्यदुच्यते तत्र तदेव सूक्ष्मरूपेण वर्तते इति। कुट्टनात् धान्येभ्यः प्रलाः, दुग्धात् गोक्षीरं च अभिव्यक्तानि भवन्ति। असद्वस्तु नाभिव्यज्यते,
कदापि नोत्पद्यते च। वस्तु एव नास्ति कथमुत्पद्यते? तस्मात् सत्कार्यवादे एव अत्र समर्थनीयः। कार्यकारणयोः सम्बन्धः वर्तते। कार्यसम्बन्धकारणमेव कार्यम् उत्पादयति इति अत्र अभिप्रायः। तदा सदेव सौम्य इदमग्र आसीत् एकमेवाद्वितीयं ब्रह्म इति सदेवेदमिदानीं विभक्त नामरूपत्वेन नानारूपं जगदग्रे नामरूप विभागेनैव एकमेव आसीत्। सर्वशक्तित्वेन अधिष्ठात्रांतर सहतया अद्वितीयं चेति अनन्यत्वमेव उपपादितं। तदा तदैक्षत् बहुस्यां प्रजायेति स्रक्ष्यमाण तेजप्रभृति विविध विचित्र स्थिर त्रसरूप जगत्वेन आत्मनः बहुभवनं संकल्प्य जगत् सर्गाभिधानात् कार्यभूतस्य जगतः परमकारणात् परस्मात् ब्रह्मणि अनन्यत्वम् अवसीयते इति। अतः अभिव्यक्तम् अनभिव्यक्तं सत् एव कारणरूपेण अग्र आसीदिति स्पष्टं भवति। तर्हि किमर्थम् असदेव इदमग्र आसीत् इत्युक्तमित्युक्ते असत्कार्यवादं निषेधनम् असत्कार्यवादस्य निषेधनं कृत्वा निराकृत्य तत्र सत् निरूपणार्थं तद् वक्तव्यम्। अतः वेदे असदेव आसीदिति सदेव आसीदिति सदसदासीदिति बहुविध वाक्यसमूहः अस्माभिः दृश्यते। कार्यक्रमस्य आरम्भे एव गोपाल प्रसाद महाभागेन सद्वादस्य असद्वादस्य सदसद्वादस्य श्रुतिवाक्य प्रमाणानि मधुसूदन ओझा महाभागेन यानि उक्तानि कथितानि तानि सर्वाणि आविष्कृतवन्तः। ते आविष्कृताः। अतः वयम् एवं वक्तुं शक्नुमः, असदेव आसीदिति तदेव अनभिव्यक्तरूपेण वर्तते। अतः तं सदेव वयं भावयामः, तत् सदेव अनभिव्यक्तरूपेण वर्तते इति हेतोः असदिति वदामः इति। वस्तुतः बौद्धमते यद् असद एव अग्र आसीदिति असतः सदासीत् इति उक्तमस्ति। असतः सत् न जायते। तस्य मतस्य मतस्य निषेधयित्वा ततः निरूपणं कृतवन्तः। अतः वेदे श्रुतिः सागरः वर्तते। अतः सर्वविध विषयाः सन्ति, किन्तु वयं दार्शनिकचिन्तनेन यत् सत्यं भवति तत् स्वीकुर्मः इति उक्त्वा विरमामि।